ओम मुनित्रयं नमस्कृत्य तुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र साधारणस्वरप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तृतीयः पाठः गतपाठः प्रवृत्तः। तत्र सर्वादौ अस्माभिः चौ इति सूत्रस्थम् उदाहरणं साधितम्। चौ इत्यत्र उक्तमासीत् यत् लुप्ताकारे अञ्चतौ परे पूर्वस्य अन्तोदात्तः स्यात् उदात्तनिवृत्तिस्वरापवादः इति। देवद्रीचिन्नयतदेवयन्तः इति उदाहरणं तत्र दृष्टम्। तत्रैव वार्तिकं पठितम्। अतद्धित इति वाच्यं, तस्य अर्थः दृष्टः। चौ यः स्वरः सः तद्धिते परतः न भवति इति अर्थः, इति वार्तिकस्य अर्थः दृष्टः। दाधीचः माधूचः अत्र प्रत्ययस्वरः एव भवति इति च उक्तम्। ततः प्रत्ययस्वरः नाम आद्युदात्तश्च इति। ततः षष्ठं सूत्रम् आमन्त्रितस्य च इति पठितम्। आमन्त्रितस्य आदिः उदात्तः स्यात् इति तस्य अर्थः दृष्टः। अग्न इन्द्रवरुणमित्रदेवाः इति उदाहरणं दृष्टम्। तर्हि अग्न इन्द्रवरुणमित्रदेवाः इति सर्वेषाम् एतेषाम् आमन्त्रितसंज्ञकानाम् आदिरुदात्तः दृष्टः। ततः आष्टमिकम् आमन्त्रितस्य च इति सूत्रमपि पठितं। तस्य अर्थः दृष्टः। पदात् परस्य अपादादिस्थितस्य आमन्त्रितस्य सर्वस्य अनुदात्तः स्यात् इति। तत्रोक्तं प्रागुक्तषष्ठस्य अपवादः अयम् आष्टमिकः भवति इति। ततः उदाहरणं दृष्टम्। इमं मे गङ्गे यमुने सरस्वती। तत्र सर्वस्य अनुदात्तत्वम् अपादादिस्थितस्य गङ्गे यमुने सरस्वती इति सर्वस्यापि आमन्त्रितस्य अनुदात्तत्वम् अनुदात्तस्वरः पठितः। प्रत्युदाहरणं तु अपादादौ किं शुतुद्रीस्तोमम्। एतत् शुतुद्री इति आमन्त्रितं पादादिः वर्तते इति कृत्वा आष्टमिकेन उक्तः विषयः अत्र न प्रवर्तते इति। ततः पूर्वं पठितं सूत्रं स्मारितम्। आमन्त्रितं पूर्वम् अविद्यमानवत् इति। पूर्वमामन्त्रितम् अविद्यमानवद् भवति। ततः अग्न इन्द्र तत्रोक्तम् अत्र इन्द्रादीनां निघातो न पूर्वस्य अविद्यमानत्वेन पदात् परत्वाभावात् इत्युक्तम्। ततः पूर्वं पठितं सूत्रम् अत्र सूत्रान्तरं च स्मारितं। नामन्त्रिते समानाधिकरणे सामान्यवचनं। सामानाधिकरणे आमन्त्रिते परे विशेष्यं पूर्वम् अविद्यमानवन्ना अविद्यमानवद्भावस्य निषेधः क्रियते, नाम विद्यमानवत्वमेव भवति इति। अग्ने तेजस्विन् अग्ने त्रातः सामान्यवचनं किं पर्यायेषु मा भूत् एवं खलु इति। तत्र अग्न्ये देवी सरस्वती इत्यत्र पर्यायस्य देवी इति शब्दस्य नाम स्वरः न भवति इति, सर्वानुदात्तत्वं न भवति इति। ततः तत्र
अग्रे सूत्रं पठितं सामान्यवचनं विभाषितं विशेषवचने। तत्र भाष्ये कृता विशिष्टा व्यवस्था ग्रन्थकारेण उक्ता। अत्र भाष्ये कृता बहुवचनमिति पूरितं, सामान्यवचनमिति च पूर्वसूत्रे योजितम्। आमन्त्रितान्ते इति उक्त्वा ततः सूत्रार्थः उक्तः आमन्त्रितान्ते विशेषणे परे पूर्वं बहुवचनान्तम् अविद्यमानवद्वा विकल्पेन अविद्यमानत्वं प्राप्नोति। देवीः षडूर्वीरुरु नः कृणोत। अत्र देवीनां विशेषणं षडिति। देवाः शरण्याः, इह द्वितीयस्य निघातो वैकल्पिकः, नाम तत्र षट् इत्येतस्य अपि च शरण्याः शरण्ये इत्येतस्य च पदस्य निघातः विकल्पेन भवति। यतः बहुवचनान्तं पूर्वं यद् वर्तते आमन्त्रिते विशेषणे परे, एवं खलु, तस्य अविद्यमानवद्वा भवति, न अविद्यमानवद्भावः विकल्पेन भवति इति उच्यते। समीचीनम्। ततः सूत्रमग्रे आरब्धम् अस्माभिः सुबामन्त्रिते पराङ्गवत्स्वरे इति। अस्य पदच्छेदः दृष्टः। सूत्रार्थः तु द्रष्टव्यः वर्तते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। अग्न्ये देवी सरस्वती इति तैत्तिरीयके ब्राह्मणे सहस्रमर्ति प्रकृत्य इडेरन्ते दिते सरस्वती प्रिये प्रेयसी महिविश्रुति एतानि ते अग्न्ये नामानि। वृत्तौ तु इडे काल्ये विहव्ये इति पाठः स तु शाखान्तरे द्रष्टव्यः। समानाधिकरणग्रहणं पाणिनिमते अग्न इन्द्र वरुण इत्यादौ व्यधिकरणनिवृत्त्यर्थं भाष्यकृन्मते विस्पष्टार्थं सामान्यवचनापेक्षत्वात् तत्र सामानाधिकरण्यस्य अवश्यं स्थितत्वात्। सामान्य बहुवचनमिति पूर्वनिषेधस्यास्य विकल्पस्य च विषयविभागार्थम् इत्युक्तं। ततः देवीः षडिति। अत्र देवीरित्यामन्त्रितं नाविद्यमानवत् तेन षडित्यस्य निघातः। शरण्या इति शरणं रक्षितृत्वं तत्र साधवः शरण्याः इति यत् द्वितीयस्येति शश शब्दस्य शरण्यशब्दस्य च इत्यर्थः सुबामन्त्रिते इति। एतावत्पर्यन्तः व्याख्याभागः च अस्माभिः गते पाठे पठितः। एवं खलु। अयं तत्र तृतीयः पाठः साधारणस्वरप्रकरणस्य अस्माकं क्रमे प्रवृत्तः अभूत्। अधुना तत्र चतुर्थः पाठः साधारणस्वरप्रकरणस्यास्य अस्मत्क्रमे आरब्धः भवति। तत्र व्याख्याता कथयति परस्याङ्गवदिति, नाम सूत्रार्थः द्रष्टव्यः। मूले उक्तं खलु सुबामन्त्रिते परे सुबन्तम् आमन्त्रिते परे, सुबन्तं यत् वर्तते तत् आमन्त्रिते नाम आमन्त्रितसंज्ञके शब्दे परतः सम्बोधने विद्यमानं पदम् अथवा शब्दः कश्चन स आमन्त्रितसंज्ञां भजते इति जानीमः खलु। परे परस्य अङ्गवत्, एवं खलु, स्वरे कर्तव्ये, नाम परस्य अङ्गवत् भवति। प्रकृते अङ्गशब्दस्य यस्मात् प्रत्यये विधिस्तदादिप्रत्ययङ्गम् इति न भागः, तस्य अवयवः इति अर्थो भवति। तदेव कथयति व्याख्याता, पश्यन्तु, तस्यैव परस्य आमन्त्रितस्य अङ्गवत् अर्थात्, तत्र अर्थात् अहं सारल्याय अर्थात् इति पदं योजयन् अस्मि।
अर्थात् एकदेशवद् भवति। सम्यक्, तद्ग्रहणेन गृह्यते इत्यर्थः। एवं खलु, नाम तस्य एकदेशत्वेन भवति चेत् तर्हि परतः विद्यमानस्य यः धर्मः, यः च गुणः, सः सर्वोऽपि अस्मिन् सः सर्वः अपि अस्यापि भवति इति पूर्वं विद्यमानस्य पदस्य। सुबन्तं यत्किमपि वर्तते ततः आमन्त्रिते परे परस्य अङ्गवत्, नाम परस्य एकदेशवत् भवति, परन्तु कदा? स्वरः स्वरे कर्तव्ये सत्येव, नान्यथा। एवं खलु। तर्हि तत्र कथयति, अग्रे कथयति, उदाह्रियते किं? द्रवत्पाणि शुभस्पति इति। शुभस्पति इत्यत्र विचारः अस्ति। एवं खलु। तत्र कथयति, शुभ इति शुभेः कुबन्तात् षष्ठ्यन्तस्य, अत्र पदद्वयमस्ति। शुभः इति पति इति, पति इति पतिः, पति पत्यः, एवं रीत्या रूपाणि भवन्ति खलु। तत्र पति इति शब्दस्य पत्यः इति न, पतयः, एवं खलु, हरिवदेवकारि। तत्र पति इति शब्दस्य सम्बोधने प्रथमाविभक्तेः न सम्बोधनप्रथमायाम् अथवा सम्बोधने द्विवचने अयं प्रयोगः भवति, पति इति। शुभ इति धातुः अत्र मूले भवति। समीचीनं। तस्मात् धातोः क्विप् प्रत्ययः विधीयते। क्विप् प्रकरणं नाम कृत्सु अस्माभिः क्विप् विषये विस्तरेण पठितमेव अस्ति, वयं जानीमः। समीचीनं। शुभ इति शब्दः मूलतः सिद्धः भवति। तत्र कथयति षष्ठ्यन्तस्य, नाम शुभः, तत्र षष्ठीविभक्तेः एकवचनम् अस्ति। पति इति च अग्रे सम्बोधनान्तम् आमन्त्रितसंज्ञकञ्च पदं वर्तते। कथयति षष्ठ्यन्तस्य, नाम शुभः इति षष्ठ्यन्तस्य परशरीरानुप्रवेशे, नाम परशरीरस्य अनुप्रवेशे। अयमर्थः कस्य वर्तते? नाम तदेव उक्तं खलु, परस्य अङ्गवत्, परस्य एकदेशवत्। तर्हि परतः कः? आमन्त्रितसंज्ञकः। तस्य एकदेशवत् जातः अधुना कः? किं? षष्ठ्यन्तं शुभः इति पदं। सम्यक्। षाष्ठिकम् आमन्त्रितात्, षाष्ठिकम् आमन्त्रिताद्युदात्तं। तत्र पूर्वमुक्तं खलु, षाष्ठिकं, षाष्ठं षाष्ठिकम् इति उभयथापि प्रयोगः अस्ति। तर्हि अस्तु, तत्र किमुक्तम्? आमन्त्रितस्य आद्युदात्तः इत्युक्तं खलु। अतः प्रकृते आमन्त्रितसंज्ञकः अयं शुभः इति शब्दः भवति इति कृत्वा, नाम परशरीरे प्रवेशः जातः खलु, तद्ग्रहणेन ग्रहणं भवति इति कृत्वा आमन्त्रितत्वम् अस्य वर्तते इति कृत्वा आद्युदात्तत्वं प्रकृते भवत्येव इति भावः। सम्यक्। अग्रे कथयति, न च आष्टमिकः निघातः शङ्क्यः। सम्यक्। कुतः? पूर्वामन्त्रितस्य अविद्यमानत्वेन पादादित्वात्। सम्यक्। तत्र पश्यन्तु, पूर्वम् आमन्त्रितं किम् अस्ति? तदर्थम् उदाहरणवाक्यं द्रष्टव्यं। नाम उदाहरणं यस्मिन् वाक्ये वर्तते तद् वाक्यं द्रष्टव्यं। किं? द्रवत्पाणी शुभस्पति। तस्यापि आमन्त्रितत्वं वर्तते। अतः तस्य अविद्यमानत्वं वर्तते। केन? आमन्त्रितं पूर्वम् अविद्यमानवत्, आमन्त्रितं पूर्वम् अविद्यमानवत् इति खलु। अतः तत्र तस्य अविद्यमानवत्वात् शुभस्पति, नाम शुभः इत्येतस्य पादादित्वं गम्यते। पादादित्वं गम्यते चेत्
आष्टमिकम् आमन्त्रितस्य च इति तु तत्र प्रवृत्तिमेव नार्हति खलु। कुतः? यतः तत्र पदात् परस्य अपादादिस्थितस्य इत्युक्तं। पादस्य आदौ न स्यात्, अतः समीचीनम् इति अयमत्र विशेषः। ततः अग्रे उदाहरणान्तरं कथयति। यत्ते दिवो दुहितः अर्थभोजनम्। कथयति इह दिवशब्दस्य, दिवः इति शब्दस्य आष्टमिकः निघातः भवत्येव इति कथयति। भवत्येव इति नोक्तं मूले, तद् मया योजितं, परन्तु इह दिवशब्दस्य आष्टमिकः निघातः यः अस्ति सः तु भवति इति उच्यते। कुतः इति चेत् प्रकृते दिवः इति यः शब्दः वर्तते सः अपादादिः वर्तते, पदात् परतः वर्तते। ततः पूर्वं किं पदं वर्तते? ते इति पदं वर्तते। अतः पदात् परस्य अपादादिस्थितस्य आमन्त्रितस्य सर्वस्य अनुदात्तः स्यात्। अत्र दिवः इति आमन्त्रितत्वं भजते। कुतः? सम्बोधने एव तद्वर्तते। अपि च मम पुस्तके इह्र इति जातमस्ति, वस्तुतः सः हकारः एव। इह दिवशब्दस्य आष्टमिकः निघातः इति उच्यते। समीचीनम्। अग्रे कथयति परशुना वृश्चम् इति। इदमस्य सूत्रस्य उदाहरणान्तरं वर्तते। कस्य? सुबामन्त्रिते पराङ्गवत्स्वरे। तत्र परशुना इति सुबन्तं वर्तते, ततः आमन्त्रितं परतः वर्तते इति कृत्वा परस्य अङ्गवत्वं प्राप्नोति परशुना इति पदम् इति कृत्वा षाष्ठं यद्वर्तते आमन्त्रितस्य च इति सूत्रं, तेन सूत्रेण आमन्त्रितस्य आद्युदात्तः स्यात्। परशुना इत्यत्र पकारात् परतः अकारः उदात्तसंज्ञकः भवति इति भावः। समीचीनम् इति अयमत्र कश्चन विशेषः भवति सूत्रे। विशिष्टा काचित् एषा व्यवस्था। स्वरे पराङ्गवत्वम् इति। ततः प्रकृते वार्तिकम् एकं वर्तते, एतत् पठामः। व्याख्याता इङ्गितं करोति। षष्ठ्यामन्त्रित मूलं पश्यामश्चेत् षष्ठ्यामन्त्रितकारकवचनम् इति। वार्तिके पदच्छेदः आदौ ज्ञेयः। षष्ठी आमन्त्रितकारकवचनम् अथवा समासः अस्ति इति भाति। षष्ठी च आमन्त्रितञ्च षष्ठ्यामन्त्रितं षष्ठ्यामन्त्रितं चेत् कारकवचनं च षष्ठ्यामन्त्रितकारकवचनम् एवं संगतिः जायते वा इति पश्यामः। तत्र षष्ठ्यन्तम् आमन्त्रितसंज्ञकञ्च यद्वर्तते तस्य यत् कारकं वर्तते तत् पराङ्गवत्वं प्राप्नोति इति। तत्र उक्त अर्थः साक्षात् उक्तः वर्तते। मूले पश्यामश्चेत् तत्र उक्तं षष्ठ्यन्तम् आमन्त्रितान्तं प्रति, षष्ठ्यन्तम् आमन्त्रितान्तं प्रति यत्कारकञ्च इति परिगणनं कर्तव्यम् इत्यर्थः। एषः तु परिगणनविषये कथयन्नस्ति, साक्षात् वार्तिकस्य अर्थं न उक्तवान्। प्रकृते वार्तिकस्य अर्थः नाम षष्ठ्यन्तं यत् पदं भवति तत्प्रति आमन्त्रितसंज्ञकञ्च यत् पदं भवति तत्प्रति यत् कारकं भवति तत्कारकवाचकं यत् पदं तत् आमन्त्रितसंज्ञके पदे परतः पराङ्गवत्वं प्राप्नोति इति उच्यते।
तत्र व्याख्याता किं कथयति इति पश्यामः। तत्र परुषुना वृश्चन् इति पश्चात् कथयन् अस्ति खलु। पश्यामः व्याख्यातुः क्रमेण गच्छामः। अत्र षष्ठीशब्देन षष्ठ्यर्था विभक्तिः उच्यते खलु। षष्ठीशब्देन षष्ठीनिमित्तं षष्ठीं निमित्तीकृत्य या विभक्तिः भवति सा विभक्तिः प्रकृते उच्यते। तेन गोषु स्वामिन् इत्यत्रापि पराङ्गवद्भावः सिद्ध्यति। प्रकृते गोषु इति षष्ठ्यर्थः सप्तमी विभक्तिः वर्तते, अतः तत्र पराङ्गवद्भावः भवति इति भावः। वस्तुतः मूलं पश्यामश्चेत् तत्र परुषुना वृश्चन् इत्येतस्य विवरणं पश्चात् कथयन् अस्ति ग्रन्थकारः। तदनन्तरं तत्र षष्ठ्यामन्त्रितान्तं यत्कारकमिति एतद्विषये विवरणं कुर्वन् अस्ति। षष्ठ्यामन्त्रितकारकवचनम् इति एतं विषयं किञ्चित् पूर्वमपि आरब्धवान् अस्ति। नाम व्याख्यातुः विवरणं किञ्चित् अत्र भ्रान्तिजनकम् अस्ति, अतः अत्र जागरूकाः भवन्तु। परशुना वृश्चन् इति एतस्मिन् विषये अस्माभिः पूर्वमेव विवरणं कृतं खलु। तत्र कथयति किम् आङ्परयोः खनिष्रुभ्याण्डिच्च इति कुप्रत्ययान्तः अन्तोदात्तः। सम्यक्। तत्तु परशुना वृश्चन् इत्यत्र तत्र इत्यत्र अस्माभिः स्पष्टता कृता। तत्र परशुना इत्यस्य रूपसिद्धिः स्मारिता वर्तते। किम् औणादिकं सूत्रं खलु। खनिष्रुभ्याण्डिच्च इति कुप्रत्ययान्तः अन्तोदात्तः भवति अयं। परन्तु आद्युदात्तत्वं षाष्ठेन अत्र सिद्ध्यति आमन्त्रितस्य च इत्यनेन, एवं खलु। यतः आमन्त्रितस्य आदुदात्तः स्यात् इति तेन उच्यते। सम्यक्। अधुना आगच्छन्तु वार्तिकं प्रति। तत्र कथयति व्याख्याता षष्ठ्यन्तम् आमन्त्रितान्तं प्रति यत्कारकमिति। व्याख्याता कथयति यद्यप्यामन्त्रितस्य द्रव्यवचनत्वात् न कारकापेक्षा। द्रव्यवचनत्वं भवति कस्य? आमन्त्रितस्य। द्रव्यञ्च नाम तदस्माभिः पूर्वं पठितं वर्तते। चादयो सत्त्वे इत्यादिषु द्रव्यवचनत्वान्न कारकापेक्षा, तथापि आमन्त्रिततया धातुवाच्या या क्रिया, आमन्त्रिततया धातुवाच्या या क्रिया भवति तस्याः तदपेक्षा अस्ति इति तत्कारकम् इत्यर्थः। इति अस्य वार्तिकस्य अर्थो भवति। मूले तु कथयति नाम षष्ठ्यन्तम् आमन्त्रितं प्रति यत्कारकं च इति परिगणनं कर्तव्यं। नाम षष्ठ्यन्तं प्रति आमन्त्रितं प्रति च किं किं कारकं भवति तत्परिगणनं कर्तव्यं। तादृशस्थाने एव तत्र सुबामन्त्रिते पराङ्गवत्स्वरे इत्यनेन पराङ्गवद्भावः भवति इति द्रष्टव्यं। तानि च उदाहरणानि अस्माभिः साधितानि एव। शुभस्पति इति, अपि च परशुना वृश्चन् इति। नाम वस्तुतः अत्र षष्ठ्यन्तं यद् वर्तते तत् आमन्त्रितसंज्ञकं भवेत् इति। अतएव उक्तं षष्ठ्यन्तम् आमन्त्रितान्तं प्रति यत् कारकं च, तत्र आमन्त्रिततया धातुवाच्या या क्रिया सा तत्र अपेक्षिता भवति। तादृशं कारकं तत्र भवेत् इति सूत्रे एव एतादृशं वचनं कर्तव्यमिति अस्य नाम वार्तिककृतः अपेक्षा वर्तते। तेनेह न अग्रे कथयति प्रत्युदाहरणेन स्पष्टता स्यात्। किम् अयमग्ने जरिता। व्याख्याता शेखरकारः अपि तद् शेखरकारस्य पङ्क्तिद्वयमेव आनीय अत्र स्थापितवान् अस्ति। एषः किं
सुबोधिनीकारः किं कथयति शेखरमपि पश्यामः अत्र षष्ठीशब्देन तदर्थः विभक्तिरुच्यते तेन गोषु स्वामिन्नित्यत्र पराङ्गवत्वं सिद्धमित्याहुः। अग्रे कथयति आमन्त्रितान्तं प्रतीति मूले उक्तं खलु तद् व्याख्याति आमन्त्रितार्थैः एकदेशक्रियां प्रतीत्यर्थः मद्राणां राजन् सूच्या सीवन् इत्युदाहरणे अत्र विशिष्टस्य आमन्त्रिताद्युदात्तत्वम् अत्रेदं बोध्यं षष्ठ्यन्तस्य कारकस्य च समानाधिकरणं यद् विशेषणं तस्य पराङ्गवत्वम् इष्यते। पश्यन्तु अत्र मुख्यतया अवधानं कर्तव्यं षष्ठ्यन्तस्य कारकस्य च समानाधिकरणं यद् विशेषणं तस्यापि पराङ्गवत्वम् इष्यते। तेन ऋद्धस्य राज्ञः पुरुषः तीक्ष्णया सूच्या सीव्यन्नित्यादौ पदत्रयस्यैकम् आद्युदात्तत्वं भवति इति उच्यते। सम्यक्। अतः अत्र तदेव वस्तुतः सरलतया कथनीयं चेत् नाम षष्ठ्यन्तं यद्वर्तते तस्य एव नाम तदेव आमन्त्रितत्वं तत्र प्राप्नुयात् पराङ्गवद्भावद्वारा तस्य एव नाम षष्ठ्यन्तस्य एव आमन्त्रितभूतस्य पराङ्गवत्वं भवति इति। पराङ्गवत्वम् आमन्त्रितत्वं च पराङ्गवद्भावद्वारा अत्र लब्धमेव भवति खलु। अधुना प्रत्युदाहरणे पश्यामः तेनेह न इति कथयति। तर्हि अत्र वयं द्रष्टुं शक्नुमः अयम् अग्ने एतेन अग्ने तर्हि अग्ने इति एतस्य तत्र आमन्त्रितत्वं भवति सम्बोधनत्वात्। तर्हि अयम् अपि च एतेन इत्यनयोः षष्ठ्यन्तत्वं नास्ति इति कृत्वा पराङ्गवद्भावः न भवति इति। पराङ्गवद्भावः न भवति इति कृत्वा आमन्त्रितधर्मः तस्मिन् न प्रविशति। तेन साष्ठ्येन सामन्त्रितं च इत्यनेन सूत्रेण तत्र अद्युदात्तत्वमपि न भवति इति अहम् अवगच्छन्नस्मि। अग्रे कथयति समर्थानुवृत्त्या वा सिद्धम् इत्यत्र सुबोधिनीकारः मौनं तिष्ठति किमपि नोक्तवान् अस्ति। शेखरे वयम् एकवारं पश्यामः तत्र कश्चन विचारः कृतः वर्तते। सामान्येन पठित्वा यावत् अवगन्तुं शक्यते तावत् अवगत्य अग्रे गच्छामः। किं कथयति तत्र सामर्थ्यं चात्र व्यपेक्षैव शब्दाधिकारात् सा च वस्त्रं राज्ञः पुरुषागच्छा इत्यादौ वस्त्रं राज्ञः राज्ञः पुरुषः अनयोः सामर्थ्यं नास्ति अतः समासः न भवति। कुतः राज्ञः इत्येतस्य अन्वयः वस्त्रम् इत्यत्र पुरुष इत्येतस्य अन्वयः आगच्छति क्रियायां कथयति इत्यादौ पराङ्गवत्ववारणाय तवाप्यावश्यकीति भावः। तव नाम पूर्वपक्षिणः कृते इदमुच्यमानमस्ति वा इति तवाप्यावश्यकीति भावः। का व्यपेक्षा इति कथयन्नस्ति। वस्तुतः तन्निमित्तग्रहणं कार्यं क्व सूत्रे इति कथयति आमन्त्रितार्थं प्रति यन्निमित्तं तत्प्रातिपदिकं यत् तदेव पराङ्गवदित्यर्थः। एवं रीत्या सूत्रार्थः कर्तव्यः। नाम आमन्त्रितार्थं यन्निमित्तं भवति तत्प्रातिपदिकं यत् तदेव पराङ्गवत् भवति इति कथयति। अतएव गोषु स्वामिन्नित्यादेः पराङ्गवत्वसिद्धिः समर्थग्रहणानुवृत्तिस्तु भाष्यासम्मतेति निरूपितं मञ्जूषायां समासवादे इति क्व प्रकृतसूत्रे। समर्थः पदविधिः इत्यतः समर्थग्रहणानुवृत्तिः प्रकृतविषये न सम्भवति इति न भवति नाम भाष्ये न सम्मता वर्तते इति मञ्जूषायां समासवादे मया प्रतिपादितमिति नागेशः कथयति। स्वरे इत्युक्तेः कूपे सिञ्चन्नित्यादौ पराङ्गवत्स्वरे तद्विषये कथयन्नस्ति वा इति भाति। इत्यादौ षत्वादिकन्न न च पूर्वस्य पराङ्गवत्वेन पूर्वस्मिन् परप्रयुक्तकार्यप्रवृत्तिः स्वनिष्ठस्वाश्रयनिवृत्तिश्चास्तु परस्मिंस्तु पूर्वनिष्ठकार्यप्रवृत्तौ तन्निष्ठस्वाश्रयनिवृत्तौ च मानाभावात् पदादित्वेन नशत्वप्राप्तिः तथा चर्मन्नमन् इत्यादौ अवखण्डपदत्वाभावेन
णत्वप्राप्तिश्च न इति स्वरग्रहणं व्यर्थमिति वाच्यं। भाष्ये प्रत्याख्यातत्वेन इष्टापत्तिः। परग्रहणं स्पष्टार्थम्। अङ्गग्रहणम् उभयोः आद्युदात्तत्वाभावाय वत्करणात् स्वाश्रयमपि तेनां कुण्डेनाटन्नित्यादौ आम एकान्तरमिति अटन्नित्यस्य निघाताभावे कुण्डेन इत्यस्यापि न भवति इति एतावत् विस्तृतं विवेचनं भाष्यग्रन्थं पुरस्कृत्य नागेशेन प्रकृते कृतं वर्तते। अतः यावत् शक्यमत्र अवगन्तुं यत्नः शक्यः। परन्तु समर्थानुवृत्त्या वा सिद्धम् इति यदुच्यमानं वर्तते तत्र दीक्षितेन मूले तस्य तु भाष्य असम्मतत्वं वर्तते इति नागेशः तत्र नाङ्गीकुर्वन्नस्ति। अतः भाष्यस्थः महान् सैद्धान्तिकः विचारः अत्र कश्चन वर्तते इति कृत्वा एव सुबोधिनीकारः अपि एतं विषयं न स्पृशति इति मम भाति। अस्तु, इदानीं वयमग्रिमं वार्तिकम् अत्र पठामः, तस्य उदाहरणं च पश्यामः। तत्र वार्तिकं भवति इत्थं। पूर्वाङ्गवच्चेति वक्तव्यं। सम्यक् अस्माभिः एतावता पराङ्गवद्भावः कृतः खलु। पूर्वाङ्गवद्भावः एतेन वार्तिकेन अधुना क्रियमाणः वर्तते। तत्र छन्दसि परस्यापि पूर्वाङ्गवद्भावः भवति इति अर्थः अवगन्तव्यः। एतावता पूर्वं विद्यमानस्य पराङ्गवद्भावः, इदानीं परतः विद्यमानस्य पूर्वाङ्गवद्भावः भवति, तावदेव। फलं किम् उदाहरणे स्पष्टीभविष्यति। तत्र व्याख्याता उदाहरणं प्रति इङ्गितं करोति, कथयति पितर्मरुतामिति इति। तत्र व्याख्याता कथयति अत्र मरुताम् इति परं पदं पूर्वस्य पितर इत्यस्य अङ्गवत् भवति। पितः इति तत्र आमन्त्रितसंज्ञकं वर्तते, एवं खलु। कुतः? यतः सम्बोधने वर्तते पितः इति। सम्बोधनान्तस्य अत्र आमन्त्रितत्वं भवति। आमन्त्रितत्वं भवति इति कृत्वा पराङ्गवद्भावः अत्र भवति, एवं खलु। पितर इति पराङ्गवत्वं प्राप्नोति। पराङ्गं किं, परं किं वर्तते? मरुताम् इति वर्तते। तद्वत् इदम् आमन्त्रितसंज्ञकमपि भवति। मरुताम् इति यत् परतः विद्यमानं पदं वर्तते, तत् परतः विद्यमानं पदम् इदानीम् आमन्त्रितधर्मं प्राप्नोति। तदेव अग्रे व्याख्याता कथयति पितर् इति आमन्त्रितनिघातेन अनुदात्तः। सम्यक्। तत्र आष्टमिकेन आमन्त्रितस्य चैत्यनेन ततः परं मरुताम् इत्येतदपि अनुदात्तमेव भवति इत्यर्थः। सम्यक्। यथा आमन्त्रितत्वं तेन प्राप्तम्, अपादादित्वं च तस्य वर्तते इति कृत्वा तस्यापि आष्टमिकं तत्र आष्टमिकम् अनुदात्तत्वं प्रवर्तते, सर्वानुदात्तत्वं प्रवर्तते इति भावः, एवं खलु। एवमेव उदाहरणान्तरं पश्यन्तु। प्रतित्वा दुहितः दिवः, प्रतित्वा दुहितः दिवः प्रकृते दुहितः इति सम्बोधनान्तत्वं वर्तते खलु। अतः परतः विद्यमानं यद् वर्तते दिवः इति पदं, तस्य तत्पदं प्रकृते पूर्वाङ्गवद्भावं प्राप्नोति, एवं खलु। पूर्वं किं वर्तते? दुहितः इति आमन्त्रितसंज्ञकं वर्तते। अतः आमन्त्रितसंज्ञकवत् दिवः इत्यपि पदं भवति इति भावः। अतः आष्टमिकेन आमन्त्रितस्य चैत्यनेन अत्र
अस्य दिवः इत्येतस्यापि सर्वानुदात्तत्वं भवति। तच्च पूर्वमस्माभिः पठितम् अस्ति एव। समीचीनम्। इति एतावान् अयं विशेषः प्रकृते भवति। अत्र पुनः अग्रे वार्तिकम्। व्याख्याता तु तत्र कथयति, इङ्गितं करोति वार्तिकं प्रति। अव्ययानान्नेति मूले कश्चन दोषः जातः अस्ति इति भाति। अव्ययानां च इति जातमस्ति, तत्र वयम् अव्ययानां न इति कुर्मः। अव्ययानां न निषेधः अयम्। अव्ययानां न इति वार्तिकस्य अर्थः कः इति चेत् नाम अव्ययस्य पूर्वाङ्गवद्भावः न भवति। नाम इतः प्राक्तनवार्तिकेन यदुक्तं किं पूर्वाङ्गवच्चेति वक्तव्यं, सः पूर्वाङ्गवद्भावः अव्ययानां न भवति इत्यर्थः। एवं तत्र उदाह्रियते किम्, उच्चैः अधीयान, सम्यक् प्रकृते अधीयान इति सम्बोधनान्तम् आमन्त्रितसंज्ञकत्वं च वर्तते। तथापि अत्र वस्तुतः पूर्वाङ्गवद्भावस्य निषेधः अयं न, पराङ्गवद्भावस्य अयं निषेधः इति चिन्तयामि अहं। यतः पश्यन्तु, उदाहरणं पश्यन्तु। तत्र अव्ययानां न, नाम अव्ययानां पराङ्गवद्भावः न भवति इति कृत्वा अव्ययं किम् अस्ति, उच्चैः इति अस्ति। तर्हि एतद् पराङ्गवद्भावं केन प्राप्नोति, सुभामन्त्रिते पराङ्गवत्स्वरे इत्यनेन खलु प्राप्नोति। अतः अधीयान इति यत् सामन्त्रितं वर्तते, आमन्त्रितं वर्तते, तस्य आमन्त्रितधर्मः उच्चैः इत्यत्र न प्रविशति इति कृत्वा षाष्ठं प्रकृते आद्युदात्तत्वमपि न भवति इति भावः। अतः अव्ययानाम् एषा व्यवस्था नास्ति इत्युच्यते। अत्र व्याख्याता किं कथयति तत् पश्यामः। अव्ययानान्नेति तेन उच्चैः अधीयान इत्यत्र आमन्त्रितस्य च इति आद्युदात्तत्वं न, एवं खलु। उच्चैः इत्येतस्य आद्युदात्तत्वं न भवति इति उच्यते। कुतः, पराङ्गवद्भावत्वमेव न जातं, तस्य आमन्त्रितत्वमेव न लब्धम् इति कृत्वा। न च निषेधवैयर्थ्यं, नाम निषेधवैयर्थ्यम् इति न वक्तव्यं। कुतः न वक्तव्यं कथयति, निपाताः आद्युदात्ताः इति आद्युदात्तत्वस्य अनिवारणात् इति वाच्यं। निपाताः आद्युदात्ताः इत्युच्यते भाष्यादिषु। तत्र कथयति, स्वरादिषु अन्तोदात्तयोः उच्चैः नीचैः शब्दयोः पाठात्। तत्र अन्तोदात्तत्वेन एतौ पठितौ वर्तेते इति कृत्वा प्रकृते आद्युदात्तविधानाय अव्ययानां न इति निषेधः प्रकृते उच्यते। तच्च तदा एव यदा प्रकृते नाम अव्ययानां न इत्यनेन पराङ्गवद्भावस्य निषेधः उच्यते, एवं खलु। पराङ्गवद्भावस्य निषेधे सति उच्चैः इत्येतस्य आमन्त्रितत्वं न भवति, एवं खलु। आमन्त्रितस्य आद्युदात्तः स्यात् इति खलु उच्यते। न प्रायः मया कृतं विवेचनं किञ्चित् परिष्कारम् आवहति। एतद् पूर्वाङ्गवच्चेति वक्तव्यम् इत्येतस्यैव निषेधः, एवं खलु। तत्र पश्यन्तु, व्याख्याता कथयति, तेन उच्चैः अधीयानः इत्यत्र आमन्त्रितस्य च इति उदात्तत्वं न। परन्तु एकः संशयः जायते, नाम पूर्वाङ्गवद्भावस्य यदि अत्र निषेधः उच्येत, एवं खलु, तर्हि उच्चैः अधीयान इत्यत्र उच्चैः इति आमन्त्रितसंज्ञां तु न भजते खलु, वा न वा।
आमन्त्रित अस्तु आमन्त्रितसंज्ञां न भजते इति कृत्वा तदगतः धर्मः अधियान इत्यत्र प्रविशति। तर्हि अधियानम् इदानीम् आमन्त्रितत्वं न भजते, एवं खलु। आमन्त्रितत्वं तस्य नास्ति। आमन्त्रितत्वं नास्ति इति कृत्वा एव तत्र आमन्त्रितस्य च इति षाष्ठम् आद्युदात्तत्वं न प्रवर्तते। तर्हि पूर्वाङ्गवच्चेति वक्तव्यम् इत्यत्र पूर्वं विद्यमानः आमन्त्रितसंज्ञकः वा अनामन्त्रितसंज्ञकः वा सर्वोपि गृहीतुं शक्यः इति अहं चिन्तयामि। सम्यक्। तर्हि पूर्वाङ्गवच्चेति वक्तव्यमिति वार्तिकस्य अयं निषेधः इति अहम् अवगच्छन्नस्मि। भवन्तः श्रोतारः अपि तत्र एतत् पश्यन्तु, चिन्तयन्तु। अग्रे कथयति न च निषेधवैयर्थ्यं, नाम निषेधस्य वैयर्थ्यं न वक्तव्यं। कुतः? निपाताः आद्युदात्ताः इति आद्युदात्तस्य अनिवारणात् इति वाच्यम्। एवं खलु। स्वरादिषु तर्हि नाम एवं न वक्तव्यं। कुतः? तर्हि अग्रे कथयति स्वरादिषु अन्तोदात्तयोः उच्चैः नीचैः शब्दयोः पाठात्। नाम अन्तोदात्तत्वेन स्वरादिषु एतद्वयं नाम एतन्निपातद्वयं तत्र पठ्यते इति भावः। तत्र आद्युदात्तत्वं न भवतु एतस्य कृते अस्य वार्तिकस्य प्रयोजनमस्ति इति कथयति। एवं किल। अग्रे अग्रिमं वार्तिकमस्ति अव्ययीभावस्य त्विष्यते। मूलं पश्यामश्चेत् तत्र अव्ययीभावस्य त्विष्यते इति वार्तिकमस्ति। कः अर्थः? वार्तिकस्य अर्थं कथयति व्याख्याता। अव्ययीभावश्च इति अव्ययीभावसंज्ञासूत्रे लुङ्मुख स्वरोपचाराः इति गणनात् अन्यत्र अव्ययसंज्ञाभावेन अव्ययानान्न इति निषेधः न प्रवर्तते इति भावः। नाम अव्ययानां निषेधः इति अव्ययीभावसमासे निष्पन्नानाम् अव्ययीभावानां विषये न प्रवर्तते। अव्ययीभावसंज्ञकस्य पूर्वाङ्गवद्भावः तु इष्यते एव इति भावः। एवं खलु। तेन किं? तेन तत्र उदाह्रियते किम्? उपाज्ञधीयान इति। उपाज्ञधीयान व्याख्याता कथयति पराङ्गवद्भावेन आमन्त्रितस्य आद्युदात्तत्वम् इति। नाम प्रकृते पराङ्गवद्भावः भवति। तर्हि अव्ययीभावस्य त्युष्यते इति यदि उच्यते तर्हि नाम अव्ययीभावस्य किम् इष्यते? अव्ययीभावस्य पराङ्गवद्भावः इष्यते इति खलु अर्थः आगतः। तत्र निषेधः न भवति। तर्हि निषेधः अपि कस्य कृतः आसीत्? अव्ययानान्न इत्यनेन। तर्हि पराङ्गवद्भावस्य एव निषेधः खलु कृतः सः। अतः पुनः यद् व्याख्यानं मया आरम्भे आरब्धं पराङ्गवद्भावस्य अयं निषेधः तद्दृष्ट्यापि इदम् आलोचनीयं। यदि व्याख्यातुः शृणुमः सः कथयन्नस्ति उपाज्ञाधीयान नाम उपाग्नि अधीयान इति। उपाग्नि इति यः शब्दः वर्तते सः पराङ्गवद्भावं प्राप्नोति। अधीयान इति आमन्त्रितत्वं वर्तते, तेन पराङ्गवद्भावं पुरस्कृत्य प्रकृते आमन्त्रितत्वं भवति। यथा शुभस्पति इत्यादिषु पठितम्। आमन्त्रितस्य इति आद्युदात्तत्वं, तस्य आद्युदात्तत्वं भवति इति भावः न वा? एवं तर्हि यदि एवं पश्यामः नाम आद्युदात्तत्वं भवति इति यदि पश्यामः पराङ्गवद्भावेन आमन्त्रितस्य इत्युदात्तत्वं नाम आमन्त्रितस्य इत्यनेन उदात्तत्वं भवति। परः कः वर्तते अत्र? अधीयान सम्बोधने अस्ति खलु। तर्हि पूर्वं किं वर्तते? अव्ययीभावस्थम् उपाग्नि इति अस्ति खलु। तस्य आद्युदात्तत्वं विधातव्यं चेत् तेन पराङ्गवद्भावः प्राप्तव्यः खलु। पराङ्गवद्भावः प्राप्तव्यः चेत् तर्हि अव्ययीभावस्य त्युष्यते इति निषेधः अथवा निषेधः यः कृतः तस्य बाधकं किमपि अपेक्षितं खलु। तर्हि एतेन ज्ञायते अव्ययानान्न इति यद्वचनं तद्वचनं पराङ्गवद्भावस्य एव निषेधाय।
एवं खलु अत एव उच्चैः अधीयान इत्यत्र अधीयान इति तत्र यद् सम्बोधनान्तं वर्तते अव्ययानान्न इत्यत्र तद्गतधर्मं पराङ्गवद्भावत्वेन उच्चैः इति अव्ययं न प्राप्नोति इति कृत्वा तस्य आद्युदात्तत्वमपि न भवति। तदेव स्पष्टतया उक्तं व्याख्यात्र पूर्वं तेन उच्चैः अधीयान इत्यत्र आमन्त्रितस्य इति आद्युदात्तत्वं न। एवं खलु इति अतः अधुना विषयः मम स्पष्टः अस्ति। तथापि यदि अहम् अत्र भ्रान्तः स्यां भवन्तः सुदीयश्रोतारः तत्र नूनमेव परिष्कुर्युः इति प्रार्थये। नाम अव्ययानां न इति स्वामन्त्रितपराङ्गवत्स्वरे इति पराङ्गवद्भावस्य निषेधः। अव्ययीभावस्य त्विष्यते अत्र तु पराङ्गवद्भावः भवेदेव अव्ययीभावनिष्पन्नस्य अव्ययस्य इति तदा तत्र सङ्गतिः भवति इति भावः। समीचीनम् इति एतावान् विशेषः एतत् सूत्रगतः एतद्वार्तिकद्वयगतः भवति। सुवामन्त्रितपराङ्गवत्स्वरे इति सूत्रगतः च भवति। इदानीं पुनः द्वितीयाध्यायस्थं विशेषम् उक्त्वा ग्रन्थकारः अष्टमाध्यायं प्रविशति। तत्र सूत्रं वर्तते। व्याख्याता यद्यपि उदाहरणविषये एव पश्यन्नस्ति, वयं सूत्रमादौ पश्यामः। मूले पश्यामः उदात्तस्वरितयोर्यणस्वरितोऽनुदात्तस्य इति अस्ति सूत्रम्। स्पष्टतया अर्थः अपि उक्तः वर्तते, परन्तु ततः पूर्वं पदच्छेदम् अत्र पश्यामः। उदात्तस्वरितयोः इति षष्ठीविभक्तेः द्विवचने इदं भवति पदम्। यणः इति पञ्चमी विभक्तेः एकवचनान्तं भवति, स्वरितः इति प्रथमान्तं भवति, अनुदात्तस्य इति षष्ठ्यन्तं भवति। एवञ्च अनेकपदमिदं सूत्रं भवति। तत्र उदात्तश्च स्वरितश्च उदात्तस्वरितौ तयोः उदात्तस्वरितयोः। कः सूत्रस्य अर्थः इति चेत् मूले पश्यामः। उदात्तस्थाने स्वरितस्थाने च यः यण्, उदात्तस्थाने स्वरितस्थाने च यः यण् ततः परस्य अनुदात्तस्य स्वरितः स्यात्। खलु नाम उदात्तस्य स्थाने कश्चन यण् आगतः स्यात् अथवा स्वरितस्य स्थाने कश्चन यण् आगतः स्यात्। तादृशात् उदात्तस्थानिकात् स्वरितस्थानिकात् यणः परतः विद्यमानः यः अनुदात्तः तस्य अनुदात्तस्य स्वरितविधानं भवति इति स्वरितविधायकम् इदं सूत्रं पठ्यते। एवं खलु मन्ये स्वरितस्वरविधानम् अस्माभिः स्वरितस्वरविधायकम् इदानीं प्रथमं सूत्रमत्र पठ्यमानं वर्तते। इतः पूर्वं तदेव उदात्तविधानम् अनुदात्तत्वविधानं वा आद्युदात्तविधानं वा अन्तोदात्तविधानं वा उदात्तानुदात्तयोः विषये चर्चा एतावता कृता अस्ति। समीचीनं। तर्हि तत्र उदाह्रियते। सूत्रार्थः अस्माकं बुद्धौ वर्तते। उदाहरणं पश्यामः। अभ्यभिः इत्यस्ति। तत्र अभि इत्यनयोः यण् क्रियते। अभि इत्यत्र पूर्वखण्डभूतः अभि इति यः वर्तते तत्र इकारस्य इको यणचि इत्यनेन यण् भवति। अभूय अभि अभ्यभि इति जायते। व्याख्याता कथयति तत्र उपसर्गाश्चाभिवर्जं कथयति। अभिशब्दः उपसर्गाश्चाभिवर्जम् इति उदात्तनिषेधात्
फिट् स्वरेण अन्तोदात्तः। इदमेकं फिट् सूत्रं वर्तते। फिट् सूत्रं, फिट् प्रकरणं, फिट् सूत्रप्रकरणमेव अस्माभिः अग्रे पठिष्यते। एतेन नाम फिट् सूत्रेण प्रकृते एतेन उपसर्गश्चाभिवर्जम् आद्युदात्तनिषेधः, आद्युदात्तनिषेधः भवति खलु। ततः अभिशब्दः यः वर्तते भिषोन्त उदात्तः तेन अन्तोदात्तत्वं भवति। तदेव कथयति व्याख्याता। तस्य नित्यवीप्सयोः इति द्वित्वं। ततः पूर्वं किम् उक्तवान्? फिट् स्वरेण अन्तोदात्तः एवं, नाम आरम्भात् प्रक्रिया सूच्यमाना अस्ति। आदौ एकः एव अभिशब्दः अत्र बुद्धौ स्थापनीयः। तस्य उपसर्गश्चाभिवर्जम् इति उदात्तनिषेधात्, नाम तत्र उदात्तत्वं क्षन्तव्यः, किम् आद्युदात्तनिषेधः, नाम आद्युदात्तत्वं तत्र न भवति। एवं खलु। अभि इति नाम तस्य आद्युदात्तत्वं भवति, परन्तु आद्युदात्तत्वस्य निषेधः उपसर्गश्चाभिवर्जम् इत्यनेन क्रियते। भिषोन्त उदात्तः इत्यनेन अन्तोदात्तत्वं च तस्य विधीयते। तादृशः यः अभिशब्दः तस्य नित्यवीप्सयोः इत्यनेन द्वित्वं भवति। सम्यक्। अभि अभि इति जायते, तस्य परमाम्रेडितम् अनुदात्तञ्च। तस्य परमाम्रेडितम् इत्यनेन द्वितीयः यः अभि इति शब्दः भवति तस्य आम्रेडितसंज्ञा भवति। एवं खलु। अनुदात्तञ्च इति अग्रे सूत्रं वक्ष्यते। तेन किं क्रियते इति परस्य अनुदात्तत्वं तस्मिन्नेव परे इकारस्य उदात्तस्य यणि कृते, नाम परतः विद्यमानस्य आम्रेडसंज्ञकः यः वर्तते अभि इति शब्दः तस्य अनुदात्तविधानं क्रियते। तादृशे अनुदात्ते परतः प्रथमं यद् अभि इति वर्तते तस्य यण् भवति। तदेव कथयति व्याख्याता। तस्मिन्नेव परे इकारस्य उदात्तस्य यणि कृते उदात्तयणः। एवं खलु। इकारः तत्र उदात्तसंज्ञकः अस्ति, सः उदात्तसंज्ञकः कथमस्ति इति उक्तमेव खलु। तर्हि इकारस्य यकारः लब्धः भवति, तस्य यणः परत्वात् परत्वात् यकारात् स्वरितः, नाम उदात्तस्वरितोः यणः स्वरितो अनुदात्तः। किमुक्तम्? उदात्तस्थाने स्वरितस्थाने च यः यण्, सम्यक् यण् लब्धः खलु। अभि इत्यत्र विद्यमानः यः इकारः सः उदात्तः, अन्तोदात्तत्वं तस्य भवति। अतः तस्य स्थाने यः यण् आगतः ततः परस्य अनुदात्तस्य स्वरितः स्यात्। परतः विद्यमानः अभि इति यद् वर्तते तस्य अनुदात्तत्वम् अनुदात्तञ्च इति वक्ष्यमाणेन सूत्रेण भवति। मानवः अतः स्वरितविधानं भवति। तद्भवन्तः मूले उदाहरणे अभ्यभि यकारात् परतः यः अकारः तत्र स्वरितचिह्नमपि द्रष्टुं शक्नुवन्ति। एवं खलु। स्वरविधानम् अत्र यदा कृतं तर्हि तत् सतिशिष्टस्वरः भवति इति कृत्वा अनुदात्तं पदमेकवर्जमित्यनेन अन्ये अत्र अनुदात्ताः चापि सम्पद्यन्ते इत्यपि अवगन्तव्यम्। एवं खलु इति अस्ति विषयः। ततः परतः विद्यमानः यः भि इति वर्तते तस्य तु एकश्रुति भवति, नाम तत्र यः कोऽपि स्वरः न तिष्ठति। एकश्रुतिविषये अस्माभिः अग्रे पठिष्यते। तत्रैव कथयति स्वरितस्य यणः। किं मूले किमुक्तवान्? स्वरितस्य यणः नाम उदाहरणमुच्यते इति भावः। एतावता उदात्तस्य यणः परतः विद्यमानस्य अनुदात्तस्य स्वरविधानं कृतम्। इदानीं तत्र स्वरितस्य यणः परतः विद्यमानस्य नैव तथैव खलु। उदात्तस्थाने स्वरितस्थाने च यः यणः परतः विद्यमानस्य स्वरितविधानस्य उदाहरणम् उच्यते इति भावः।
यतः प्रकृतसूत्रेण तु स्वरितविधानमेव खलु क्रियते। मूले उच्यते खलप्व्याशा इति कथयति। खलप्व्याशा, खलप्सि इति सप्तम्यन्तं पूर्वपदं भवति, आशा इति अपरं पदं भवति। तत्र कथयति व्याख्याता, खलपू शब्दः कृदुत्तरपदप्रकृतिस्वरेण अन्तोदात्तः। खलं पुनाति पूर्वं खलपू शब्दः साधितः खलु, खलपूर्वकात् पूधातोः क्विब् भवति, तस्य सर्वलोपः भवति, खलपू इति सिद्ध्यति। गतिकारकोपपदात् कृत् इति सूत्रमग्रे पठिष्यते। तेन सूत्रेण खलपू शब्दः अन्तोदात्तः भवति। सम्यक्। सूत्रार्थेन किं सूत्रेण किम् उक्तम्? उदात्तस्थाने स्वरितस्थाने च यः यण्। अस्तु पश्यामः। ततः अग्रे कथयति तस्य ओः सुपीति यण्, तेन यण् भवति। खल पु ऊकारस्य वकारः भवति। खलप व खलप्व नैव खलप्वि खलपु। अत्र एतत् सूत्रं कुतः स्मर्यते इति द्रष्टव्यम्। ओ सुपीति यण्, सः उदात्तयण्। ततः परः ङि प्रत्ययः सुप्त्वात् अनुदात्तः। खलपू इत्यत्र तु यणः प्रसङ्गः नास्ति खलु। खलप्व्याशा इत्यत्र तु खलप्वि इति सप्तम्यन्तं वर्तते किल, एवं खलु। सप्तमीविभक्तेः एकवचने ङि इति प्रत्ययः आयाति। आमां सत्यं सत्यं सत्यं। ङि इति प्रत्यये परतः ओ सुपि इत्यनेन यण् भवति इति भावः। सम्यक्। तच्च पूर्वं पठितमेव अस्ति। अतः खलप्वि इति जायते। कथयति ओः सुपीति यण् स च उदात्त यण्। ततः परः ङि प्रत्ययः सुप्त्वात् अनुदात्तः। सम्यक्। तस्य अनेन स्वरितः। एवमेवं खलप्वि इति पदे एव ङि प्रत्ययः यः सुप्त्वात् अनुदात्तः भवति, अनुदात्तौ सुप्पितौ इत्यनेन, तस्य प्रकृतसूत्रेण किम्? उदात्तस्वरितयोर्यणः स्वरितो अनुदात्तस्य। एवं खलु। नाम खलपू शब्दः साधितः, ततः ङि प्रत्ययः क्रियते। खलपू ङि इत्यवस्थायाम् ओः सुपि इत्यनेन यण् भवति। अयं यण् यः वर्तते सः उदात्तयण् वर्तते। सम्यक्। ततः परतः ङि प्रत्ययः सुप्त्वात् अनुदात्तः भवति। अतः खलपू इ इत्यवस्थायाम् ऊ स्थाने व आगतः। खलप्व अपि च इ इति तादृशावस्थायाम् उदात्तस्थाने स्वरितस्थाने च यः यण्, प्रकृते उदात्तस्थाने आगतः यः यण् वर्तते, वनवः वकारः, तस्मात् परतः विद्यमानः यः इकारः, तस्य इकारस्य प्रकृते स्वरितत्वविधानं भवति। समीचीनं। ततः परं खल्प्वि आशा, एवं खलु इत्यत्र यण् भवति। खल्प्वि आशा। परन्तु इकारः यः वर्तते सः स्वरितः वर्तते। तस्य स्थाने यः यकारः आगच्छति पुनः खलप्व्याशा इत्यत्र, नाम अयं विषयः द्वितीयस्य यणः विषये चिन्त्यमानः अस्ति। प्रथमः यण् तु खलपू ङि इत्यनयोः जातः। खलपू आशा इत्यत्र यण् क्रियमाणः। खलप्वि सप्तमी विभक्तेः एकवचने धनम् आशा इत्यत्र विचारः क्रियमाणः वर्तते। एवं खलु। तर्हि खल्प्वि आशा इत्यत्र यः यकारादेशः क्रियते सः तु स्वरितः। अतः ततः परतः आशा इत्यस्य यः आकारः वर्तते तस्य उदात्तस्वरितो यणः स्वरितो अनुदात्तस्य इत्यनेन पुनः स्वरितविधानं भवति। सम्यक्। अन्ततः स्वरितप्रत्ययः एव तत्र भवति। खलप्व्याशा। एवं खलु। तत्र इदानीं ग्रन्थकारः अग्रे विशिष्टं विचारं कथयन् अस्ति। तं विशिष्टं विचारं वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः।
मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च निर्गुण्यैर्महर्षिभिरहरदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तत्र साधारणस्वरप्रकरणस्यास्य चतुर्थः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।